ॐ अचिन्त्यशक्तये नमः ॐ अनघाय नमः ॐ अक्षोभ्याय नमः ॐ अपराजिताय नमः ॐ अनाधवत्सलाय नमः ॐ अमोघाय नमः ॐ अशोकाय नमः ॐ अजराय नमः ॐ अभयाय नमः ॐ अत्युदाराय नमः ॐ अघहराय नमः ॐ अग्रगण्याय नमः ॐ अत्रिजासुताय नमः ॐ अनन्तमहिम्ने नमः ॐ अपाराय नमः ॐ नमः ॐ अन्नदाय नमः ॐ अव्यजाय नमः ॐ अनन्दमोक्षदाय नमः ॐ अनाधये नमः ॐ अप्रवेयाय नमः ॐ अक्षराय नमः ॐ अच्युताय नमः ॐ अकल्मषाय नमः ॐ नमः ॐ अग्रतुल्याय नमः ॐ अमितविक्रमाय नमः ॐ अनाथनाथाय नमः ॐ अमलाय नमः ॐ अप्रमत्ताय नमः ॐ अमरप्रभवे नमः ॐ अरिन्दमाय नमः ॐ अखिलाधाराय नमः ॐ अनिमादिगुणाग्रण्याय नमः ॐ अचञ्चलाय नमः ॐ अमरस्तुत्याय नमः ॐ अगलङ्गाय नमः ॐ अमिकाशणाय नमः ॐ अग्निभुवे नमः ॐ अनवज्राङ्गाय नमः ॐ अद्भुताय नमः अभीष्टदायकाज नमः ॐ अतीन्द्रियाय नमः ॐ अमेधात्मने नमः ॐ अदृश्याय नमः ॐ अव्यक्तलक्षणाय नमः आपद्विनाशकाय ॐ आपद्विनाशगाजनमः ॐ आर्यायनमः ॐ आड्यायनमः ओम् आगमसंस्तुताय नमः ओम् आर्तसंरक्षणाय नमः ॐ आद्याय नमः ओम् आनन्दाय नमः ॐ आर्यसेविताय नमः ओम् आश्रितेष्ठार्तवरदाय नमः ॐ आनन्दिने नमः ओम् आर्तबलप्रदा